எப்படி இந்த காலேஜ் யூனிவர்சிட்டியில் செமினார்கள்லாம் நடத்துகிறாலோ அது மாதிரி நிறைய சபைகள்லாம் நடத்தி நிறைய ரிசர்ச் எல்லாம் பண்ணி வேதங்கள் நமக்காக வந்திருக்கு. வேதாகா சர்வஹிதார்த்தாய, அந்த வேதங்களை சரியான முறையில் பாதுகாத்து வித்யை ரட்சிப்போம், வித்வான்களை போஷிப்போங்கிற நல்ல உத்தேசத்தோடு இந்த காரியக்கிரமங்கள் மேன்மேலும் வருஷா வருஷம் ஒவ்வொரு ப்ரோக்ராமை இது மாதிரி செலக்ட் பண்ணி எடுத்துட்டு இந்த ரிக்வேத பிரச்சாரம், வேத பிரச்சாரம்க்காக எல்லாரும் சேர்ந்து வேலை பண்ணி எந்த ஒரு உத்தேசத்துக்காக பெரியவா அந்த காலத்தில் 17 ரூபாயிலேருந்து ஆரம்பித்து நட்சத்திர காணிக்கைன்னு ஆரம்பித்து அவளுக்கெல்லாம் பிரசாதங்கள்லாம் அமிச்சு அப்படி ஒரு சமுதாய இயக்கமாக இதை பண்ண. அதனால எல்லாரும் ஈடுபட்டுக்கணும், அதில் எல்லாரும் ஈடுபட்டுக்கணுங்கிறது தான் ஆஸ்திகா. எல்லாருமே இந்த வேத வித்தியை வளர்க்கறதுல, சாஸ்திர வித்தியை வளர்க்கறதுல ஈடுபடணும். ஹர ஹர நம பார்வதி பதயே, ஹர ஹர மகாதேவ. अथ तृतीयाष्टके सप्तमोऽध्यायः। श्रीगुरुभ्यो नमः। हरिः ॐ। प्रभुभ्यः प्रभुभ्यो दूतमिव प्रभुभ्यः दूतमिव वाचं दूतमिवेति दूतम् इव वाचमिष्ये इष्य उपस्थिरे उपस्थिरे श्वैतारीम् उपस्थिर इत्युपस्थिरे श्वैतारीं धेनुं धेनुमीले ईल इति ईले ये वातः जूतास्तरणीभिः वाता जूता इति वातजूताः तरणीभिरेवैः तरणीभिरिति तरणिभिः एवैः परिद्यां द्यां सद्यः सद्यो अपसाः अपसो बभूवुः बभूवुरिति बभूवुः यदारम् अरमक्रन् अक्रन् ऋभवाः ऋभवः पितृभ्यां पितृभ्यां परिहिष्टि पितृभ्यामिति पितृभ्यां परिहिष्टि वेशना परिहिष्टीति परिहिष्टि वेशना दंसनाभिः दंसनाभिरिति दंसनाभिः आदित् यद्देवानां देवानामुप उपासख्यं सख्यमाजन् आजं धीरा सह धीरा तः पुष्टिं पुष्टिमावहन् अवहन् मनायै मनाया इति मनायै पुनर्ये ये चक्रुः चक्रुः पितरा पितरा युवा आहना युवा आना सना सना यूपे एव जरना यूपे वेति यूपा इव जरना शया अहना शयानेति शया अहना ते वाजाः वाजो विभ्वा विभ्वा अङ्ऋभुः बिभ्वेति विभ्वा ऋभुरिन्द्रावन्तः इन्द्रावन्तो मधुप्सरसः इन्द्रावन्त इतीन्द्रवन्तः मधुप्सरसो नः मधुप्सरस इति मधुप्सरसः नोवन्तु अवन्तु यज्ञं यज्ञमिति यज्ञं यत्संवत्सं संवत्समृभवाः संवत्समिति संवत्सं ऋभवो गां गामरक्षन् अरक्षन् यत् यत्संवत्सं संवत्समृभवाः संवत्समिति संवत्सं ऋभवो माः मा अपिंशन् अपिंशन्नित्यपिंशन् यत्संवत्सं संवत्समभारन् संवत्समिति संवत्सम् अभारन् भासाः भासो अस्याः अस्यास्ताभिः ताभिः शमेभिः शमेभिरमृतत्वम् अमृतत्वमा आशुः अमृतत्वमित्यामृतत्वम् आशुरित्या आशुः। ज्येष्ठ आह चमसा द्वा कहर करेति इति कनीयान् त्रीन् कृणवामेति इत्या आह आहेत्या आह कनिष्ठ आह चतुरस्कर करेति यदि त्वष्टा ऋभवस्तत् तत्पानयत् पनयद्वचाः वचो वः वयति हि वः सत्यमोचुः ऊचुर्नराः नरा एवाहि हि चक्रुरनु अनुस्वधाम् ऋभवो जग्मुरेताम् एतामित्येताम् विभ्राजमानांश्चमसान् विभ्राजमानानिति विभ्राजमानान् चमसाम् अहे एव अहेवावेनत् अहेवेत्यः इव अवेन त्वष्टा चतुराः चतुरो ददृश्वानिति ददृश्वान् द्वादशद्योन् द्योन् यत् यदगोह्यस्य अगोह्यस्यातिथ्ये आतिथ्ये रनन् ऋभवः सरन्ताः सुसन्तयते सरन्ताः सुक्षेत्रा अकृण्वन् सुक्षेत्रेति सुक्षेत्रा अकृण्वन् अनायन्त सिन्धून् धन्वातिष्ठन् अधिष्ठन्नोषाधीः ओषाधीर्निम्नम् निम्नमापाः आपयत्यापाः रथं ये चक्रुः सुव्रतम् नरेष्ठाम् सुव्रतमिति सुव्रतम् नरेष्ठाम् ये नरेस्थामिति नरेस्थाम् ये धेनुम् विश्वजुवम् विश्वरूपाम् विश्वजुवमिति विश्वजुवम् विश्वरूपामिति विश्वरूपाम् त आतक्षन्तु तक्ष्वन्तृभवाः ऋभवो रजिन्नाः न स्ववासः स्ववासगिति सु अवासः स्ववासः सुहस्ता स्ववासगिति सु अवासः सुहस्ता इति सुहस्ता आह अपो हि येषामजूषन्त देवा अभिक्रत्वा मनसा दीध्याना इति दीध्यानाः वाचो देवानामभवत् सुकर्मेन्द्रस्य सुकर्मेति सुकर्मा इन्द्रस्य ऋभुक्षा वरुणस्य बिभ्वेति बिभ्वा ये हरी मेधया हरी इति हरी मेधयोक्था उक्था मदन्त इन्द्राय चक्रुः सुयुजा ये सुयुजेति सुयुजा ये अश्वेत्यश्वा ते राजस्पोषम् द्रविहिनान्यस्मे अस्मे धत्त अस्मे जित्यस्मे धत्त ऋभवः क्षेमयन्तो न क्षेमयन्त इति क्षेमयन्ताः न मित्रमिति मित्रम् इदाह्नाः अह्नः पीतिमुत उत वाः ओ मदन्धुः धुर्न न ऋते श्रान्तस्य सख्याय देवा इति देवाः ते नूनमस्मे अस्मे ऋभवः अस्मे इत्यस्मे ऋभवो वसोनि तृतीये अस्मिन् सवहने दधातेति दधात ऋभुर्विभ्वा वाजाः बिभ्वेति विभ्वा वात इन्द्रो नः नो अच्छेमम् इमं यज्ञं रत्नधेयोप रत्नधेयेति रत्नधेया उपहजात यातेति हि जाता इदाहि हिवाः ओधिषणा देवी देव्यह्ना अह्नामधात् अधात् पीतिं सम्मदा आह मदा अग्मदा वः वजति वः विदानासो जन्मानः। जन्महनो वाजरत्नाः वाजरत्ना उत वाजरत्ना इति वाजरत्नाः उत ऋतुभिः ऋतुभिर्ऋभवः ऋतुभिरित्यृतुभिः ऋभवो मादयध्वम् मादयध्वमिति मादयध्वम् संवाह वो मदा आह मदा अग्महत अग्महत सम्पुरन्धिः पुरन्धिः सुवीरा पुरन्धिरिति पुरन्धिः सुवीरा आमस्मे सुवीरामिति सुवीरा अस्मे रयिम् अस्मे इत्यस्मे रयिमे राजध्वम् हे राजध्वम् ईरजध्वमिति ईरजध्वम् अयम् वाह वो यज्ञः यज्ञऋभवः ऋभवोकारी अकार्यम् यमामानुष्वत् आमानुष्वत् मनुष्वत्प्रदिवाः प्रतिवो दधिद्वे प्रतिवयति प्रदिवाः दधिद्वजति दधिद्वे प्रवाह ओच्छ अच्छा आजुजुषाणासाः जुजुषाणासो अस्तुः अस्तुरभूत अभूत विश्वे विश्वे अग्र्या अग्र्योत उत वाजाः वाजा इति वाजाः अभूतुवः ओङ्गित्यो वो विधते विधते रत्नधेयम् रत्नधेयाविदा रत्नधेयमिति रत्नधेयम् इदा नरः नरो दाशुषे दाशुषे मर्त्याय मर्त्याजेति मर्त्याय विभत वाजाः वाजा ऋभवः ऋभवो ददे ददे वाह वो मही मही तृतीयम् तृतीयम् सवानम् सवानम् मदाय मदायेति मदाय आवाजाः वाजा याता यातोप उपानः ऋभुक्षाः ऋभुक्षामहः महो नरः नरो द्रवीणसः द्रवीणसो गृणानाः गृणाना इति गृणानाः आवाह वः पीतजाः पीतजोऽभिवित्वे अभिवित्वे अह्ना अभिवित्वरित्याभिवित्वे अह्ना आमिमाः इमा अस्तम् अस्तम् नवस्वा इव ग्मन् नवस्वा इवेति नवस्वाह इव मन्निदिग्मन् आनापातः नपातः शवसः शवसो यातना यातनोप उपेमम् इमं यज्ञम् यज्ञम् नमासा नमासा हूयमानाः हूयमाना इति हूयमानाः सजोषासः सूरजः सजोषासजति स जोषासः सूरजो यस्य यस्य च स्थ स्थमध्वाः मध्वः पात पातरत्नधाः रत्नधा इन्द्रवन्तः रत्नधा इति रत्नधाः इन्द्रावन्त इतीन्द्रवन्तः सजोषा इन्द्र सजोषा इति सजोषाः इन्द्रवरुणेन वरुणेन सोमम् सोमम् सजोषाः सजोषाः पाहि सजोषा इति सजोषाः पाहि गिर्वणः गिर्वणो मरुद्भिः मरुद्भिरिते मरुद्भिः अग्रेपाभिरुतपाभिः अग्रेपाभिरित्यग्रेपाभिः ऋतुपाभिः सजोषाः ऋतुपाभिरित्यऋतुपाभिः सजोषाग्नास्पत्नीभिः सजोषा इति सजोषाः नास्पत्नीभिरत्नधाभिः नाः पत्नीभिरिति पत्नीभिः रत्नधाभिः सजोषाः रत्नधाभिरिति रत्नधाभिः सजोषा इति सजोषाः सजोषा स आदित्यैः सजोषा स इति सजोषासः आदित्यैर्मा आरजध्वम् मारजध्वम् सजोषासः सजोषास ऋभवः सजोषासजिति सजोषासः ऋभवः पर्वतेभिः पर्वतेभिरिति पर्वतेभिः सजोषासो दैव्येन सजोषासजिति सजोषासः दैव्येन सवित्रा सवित्रा सजोषासः सजोषासः सिन्धुभिः सजोषासजिति सजोषासः सिन्धुभिरत्नधेभिः सिन्धुभिरिति सिन्धुभिः रत्नधेभिरिति रत्नधेभिः ये अश्विना अश्विना ये पितरा ये य ऊती ऊती धेनुम् धेनुम् त्रदक्षुः त्रदक्षुर्ऋभवाः ऋभवो ये अश्वा अश्वेत्यश्वा ये अंसत्रा ये ऋधक् ऋधक् रोदसी ये रोदसी इति रोदसी ये विभ्वाः विभ्वो नराः। विभ्व इति विभ्वाः नरः स्वपत्यानि चक्रुः स्वपत्यानीति सु अपत्यानि चक्रुरिति चक्रुः। ये गोमन्तं वाजहवन्तं गोमन्तमिति गोमन्तं वाजवन्तं सुवीरं वाजवन्तमिति वाजवन्तं सुवीरं रयिं सुवीरमिति सुवीरं रयिं धत्थ वसुमन्तं पुरुक्षुं वसुमन्तमिति वसुमन्तं पुरुक्षुमिति पुरुक्षुं ते अग्रेपाः ऋभवः अग्रेपा इत्यग्रेपाः ऋभवो मन्दसाना अस्मे धत्त अस्मे इत्यस्मे धत्त ये च रातिं गृह्णन्तीति गृह्णन्ति आप अभूतन नपाः गोतीदृशाम अतीदृशामानिःशस्ताः अनिःशस्ता ऋभवः अनिःशस्तादित्यनिःशस्ताः ऋभवो यज्ञे अस्मिन्नित्यस्मिन् समिन्द्रेण इन्द्रेण मदथ सं मरुद्भिः सं मरुद्भिरिति मरुद्भिः सं राजाभिः रत्नधेयाय राजाभिरिति राजाभिः रत्नधेयाय देवाः रत्नधेयायेति रत्नधेयाय देवा इति देवाः इहोपा उपायात शवसो नपातः सौधन्वना ऋभवो माप अपाभूत भूतेति भूत अस्मिन् हि हिवाः वस्सवहने रत्नधेयं गमन्तो रत्नधेयमिति रत्नधेयं गमन्त्विन्द्रम् इन्द्रमनो अनुहुवः वो मदा आस इति मदा आसः अगन् ऋभूणामिह इह रत्नधेयमभूत् रत्नधेयमिति रत्नधेयम् अभूत् सोमस्य सुषूतस्य पीतिः सुसूतस्येति सुसूतस्य पीतिरिति पीतिः सुकृत्यजायत् सुकृत्यजा यत्स्वापस्यजा स्वपस्यजा च अपस्यजेति सु अपस्यजा चं एकं विचक्र चमसं विचक्रेति विचक्र चमसं चतुर्धेति चतुर्धा व्याकृणोत अकृणोत चमसं चतुर्धा सखे चतुर्धेति चतुर्धा सखेवि विशिक्ष शिक्षेति इत्यब्रवीत अब्रवीतेत्यब्रवीत अथैत ऐतवाजाः वाजा अमृतस्य पन्थां गणं देवानां ऋभवः सुहस्ता इति सुहस्ताः किं मयस्वित् किं मय इति किं मयाः स्विच्चमसः चमस एष आसयं यं काव्येन चतुरो विचक्रेति विचक्र अथा सुनुध्वं सवहनं मदाय पात ऋभवो मधोनः सोम्यस्येति सोम्यस्य शच्या अकर्त पितरा युवाना शच्या अकर्त चमसं देवपानमिति देवपानम् शच्या हरि धनुतरौ हरि इति हरि धनुतरावतष्ट धनोतराविति धनुतरौ अरष्टेन्द्रवाहौ इन्द्रवाह आवृभवः इन्द्रवाहाविति इन्द्रवाहौ ऋभवो वाजरत्ना इति वाजरत्नाः यो वाह वः सुनोत्याभिपित्वे अह्ना अभिपित्व इत्याभिपित्वे अह्नां तीव्रं वाजासः वाजासः सवानं मदायेति मदाय तस्मै रयिं ऋभवः सर्ववीरमातक्षत सर्ववीरमिति सर्ववीरम् आतक्षत तक्षत वृषणः। वृषणो मन्दसानाः मन्दसाना इति मन्दसानाः प्रातः सुतम् प्रातरिति प्रातः सुतमः पिबः अपिबो हर्यश्व हर्यश्वमाध्यन्दिरम् हर्यश्वेति हरि अश्व माध्यन्दिरम् सवाहनम् सवानम् केवालम् केवालन्ते तजितिः ते समृभुभिः प्रभुभिः पिबस्व प्रभुभिरित्रिभुभिः पिबस्व रत्नधेभिः रत्नधेभिः सखीन् रत्नधेभिरिति रत्नधेभिः सखीन्द्रियान् यान् इन्द्र इन्द्रचकृषे चकृषे सुकृत्या सुकृत्येते सुकृत्या ये देवासाः देवासो अभावत अभावता सुकृत्या सुकृत्या श्येना इव सुकृत्येति सुकृत्या श्येना इवेत् श्येना इवेति श्येनाः इव इदधि अधि दिवि दिवि निषेद निषेदेति निषेद ते रत्नम् रत्नम् धात धात शपसः शपसो नपातः नपातः सौधन्वनाः सौधन्वना अभावत अभावतामृता आसः अमृता आसयित्यमृता आसः यत्तृतीयम् तृतीयम् सवानम् सवानम् रत्नधेयम् रत्नधेयमकृणध्वम् रत्नधेयमिति रत्नधेयम् अकृणध्वम् तपस्या स्वपस्या सुहस्ताः स्वपस्येति सु अपस्या सुहस्ता इति सुहस्ताः तद्भवः भवः परिषिक्तम् परिषिक्तम् वः परिसिक्तमिति परिसिक्तम् व एतत् एतत्सम् सम्मदेभिः मदेभिरिन्द्रियेभिः इन्द्रियेभिः पिबध्वम् पिबध्वमिति पिबध्वम् अनश्वो जातो आणभीषुरुक्थ्यो रथाः रथस्त्रिचक्रः त्रिचक्रः परि त्रिचक्रयति त्रिचक्रः परिहि वर्तते वर्तते रजाः रज इति रजाः महत्तत् तद्वाः वो देव्यस्य देव्यस्य प्रवाचानम् प्रवाचानन्द्याम् प्रवाचानमिति प्रवाचानम् याम्रेभवः प्रभवः पृथिवीम् पृथिवीम् यत् यच्च च पुष्याथ पुष्यथेति पुष्याथ रथं ये चक्रुः सुवृतम् सुचेतसो विह्वरन्तम् सुचेतासगिति सुचेतासः अविह्वरन्तम् मनासः अविह्वरन्तमित्यविह्वरन्तम् मनासस्परि परिध्यया ध्ययेति ध्यया ताम् ऊनो ऊङ्गित्यो वा अस्य अस्य सवानस्य सवानस्य पीतरे पीतर आवाह आवाह वो वाजाः वाजा ऋभवः ऋभवो वेदयामसि वेदयामसीति वेदयामसि तद्वाह वो वाजाः वाजा ऋभवः ऋभवः सुप्रवाचनम् सुप्रवाचनम् देवेषु सुप्रवाचनमिति सुप्रवाचनम् देवेषु विभ्वः विभ्वो अभवत् विभ्व इति विभ्वः अभवन्महित्वनम् महित्वनमिति महित्वनम् जिव्रीयत् जिव्री इति जिव्री यत्सन्ता सन्ता पितरा पितरा सनाजुरा सनाजुरा पुनः सनाजुरेति सनाजुरा पुनर्युवा अहना युवा आना चरथा आय चरथा आज तक्षाथ तक्षथेति तक्षाथ एकं विचक्र चक्रचमसम् चमसम् चतुर्भुजम् चतुर्भुजम् निः चतुर्भुजमिति चतुर्भुजम् निश्चर्माणः चर्माणो गाम् गामहर्णीत हर्णीत धीतिभिः धीतिभिरिति धीतिभिः अथा देवेषु देवेष्वमृतत्वम् अमृतत्वमानश अमृतत्वमित्यामृतत्वम् आनश सृष्टि सृष्टि वा आजाः वाजा रभवः रभवस्तत् तद्वाः उक्थ्यम् उक्थ्या अमित्युक्थ्यम् ऋभुतो रजिः रजः प्रथमश्रावस्तमः प्रथमश्रावस्तमो वाजश्रुतासः प्रथमश्रावस्तमयति प्रथमश्रावः तमः वाजश्रुतासोऽयम् वाजश्रुतासजिति वाजश्रुतासः यमजीजनन् अजीजनन्नराः नर इति नराः बिभ्रतष्टो विदथेषु बिभ्रतष्टजिते बिभ्रतष्टः विदथेषु प्रवाच्याः प्रवाच्योऽयम् प्रवाच्यजिति प्रवाच्याः यन्देवासः देवासो वाथ अवथासः स विचर्षणिः विचर्षणिरिति विचर्षणिः स वाजी वाज्यर्वा अर्वासः स ऋषिः ऋषिर्वचस्य जा वचस्य जासः। सशूराः शूरो अस्ता पृतनासु दुष्टराः दुस्तरजति दुस्तराः। स राजः राजस्पोषं पोषं सः तसुवीर्यं सुवीर्यं दधे सुवीर्यपते सुवीर्यं दधेयं यं वाजाः वाजो विभ्वा अङ्गृभवाः बिभ्वेति बिभ्वा ऋभवोऽयं यमावीषुः आवीषुरित्यावीषुः श्रेष्ठं वः पेशाः पेशो अधिधायि धायि दर्शतं स्तोमाः स्तोमो वाजाः वाजा ऋभवस्तं सञ्जोजुष्टन जुष्टनेति जुष्टन धीरासो हि हिष्ठ स्था कवयाः कवयो विपश्चिताः विपश्चितस्तान् विपश्चित इति विपश्चिताः तान् वाह येना ब्रह्मणा वेदयामसि आवेदयामसि वेदयामसीति वेदयामसि योऽयमस्मभ्यम् अस्मभ्यम् धिषणाभ्यस्परि परि विद्वांसाः विद्वांसो विश्वा नर्या आहनि भोजनेति भोजहन द्युमन्तम् वाजम् द्युमन्तमिति द्युमन्तम् वाजम् वृषाशुष्ममुत्तमम् वृषाशुष्ममिति वृषाशुष्मम् उत्तममानाः उत्तममित्योत्तमम् आनाः नो रयम् ऋभवस्तक्षता तक्षतावजाः आवजाः वज इति वजाः इह प्रजामिह प्रजामिति प्राजाम् इह रयम् रराआनाः रराआना इह श्रवाः श्रवो वीरवहत् वीरवत्तक्षता वीरवदति वीरवहत् तक्षता नः नजति नः येना वयम् चितयेमाति अत्यन्यान् अन्यान्तम् तं वाजम् चित्रम् ऋभवो तदा नः नजति नः उपानः नो वाजाः वाजा अध्वरम् अध्वर्भुक्षाः ऋभुक्षा देवाः देवा यात पथिभिः पथिभिर्देवजानैः पथिभिरुते पथिभिः देवजानैरिति देवजानैः यथा यज्ञम् मनुषो भिक्ष्वा आसु दधिध्वे रन्वाः सुदिनेषु सुदिनेष्वह्ना सुदिनेष्विति सुदिनेषु अह्नामित्यह्ना देवाः वो हृदे मनसे सन्तु यज्ञा जुष्टा आसो अद्य घृतनिर्णिजः घृतनिर्णिजो गुः घृतनिर्णिजते घृतनिर्णिजः गुरुतिः गुः प्रवाह वः सुतासो हरयन्त पूर्णाः क्रत्वे दक्षा आज हर्षयन्त पीताः इति पीताः त्रिदायम् देवहितम् त्रिदायमिति त्रिउदायम् देवहितं यथा देवहितमिति देवहितम् यथा आवह वस्तोमाः स्तोमो वाजाः वाजा ऋभुक्षणो ददे वाह भजति वः जुह्वे मनुष्वत् उपारासु भिक्षु युष्मे सता युष्मे इति युष्मे सता बृहद्दीपेषु सोमम् बृहद्दीपेष्विति बृहद्दीपेषु सोममिति सोमम् पीवो अश्वा सुदत्राथाः पीवो अश्वा इति पीवाः अश्वाः सुदत्राथा हि सुदत्राथा इति सुदत्राथाः हि भूतायः अयः वाजिनः अयः शिप्राः वाजिनः सुनिष्का इति सुनिष्काः इन्द्रस्य सूनो शवसः सूनो इति सूनो शवसो नपातः नपातो नो अणुवः वश्चेति चेत्यग्रियम् अग्रियम् मदाजेति मदा आज ऋभुक्षणो रजिम् वाजे वाजिन्तहवम् वाजिन्तामयुजम् वाजिन्ताममिते वाजिन्तहवम् युजमिति युजम् इन्द्रस्वन्तम् हवामहे। हवामहे सदासातहवम् सदासातामश्विनम् सदासाताममिति सदासातहवम् अश्विनमित्यश्विनम् सेत् इन्द्रभवः प्रभवोऽयम् यमपाथ अपाथ यूयम् यूयमिन्द्राः इन्द्रश्च समर्त्यम् मर्त्यमिति मर्त्यम् स्वधीभिः धीभिरस्तु अस्तु सनिहिता सनीता मेधसा आता सः मेधसा तेति मेधसा आता सो अर्वाता अर्वतेत्यर्वाता विनाः नो वाजाः वाजारभुक्षणः ऋभुक्षणः पतः पतश्चीतन चितनयष्टहवे यष्टाव इति यष्टहवे अस्मभ्यम् सूरजः सूरजस्तुताः स्तुता विश्वाः विश्वा आशाः आशास्तरीषणि तरीषणीति तरीषणि तन्नाः नो वाजाः वाजारभुक्षणः ऋभुक्षण इन्द्र इन्द्रनासत्या नासत्या रजिम् रजिमिति रजिम् समश्वम् अश्वम् चर्षणिभ्यः चर्षणिभ्य आपुरु चर्षणिभ्य इति चर्षणिभ्यः आपुरु पुरुषस्य शस्तमघत्ताजे मघत्ताज इति मघत्ताजे उतो हि उतो इत्युतो हि वां धात्रा धात्रा सन्ति सन्ति पूर्वा पूर्वाया या पूरुभ्यः पूरुभ्यस्त्रसरस्युः पूरुभ्य इति पूरुभ्यः त्रसरस्युर्निदोषे निदोष इति निदोषे क्षेत्रासाम् ददथुः क्षेत्रसामिति क्षेत्रसाम् ददथुरुर्वरासाम् उर्वरासाम् घनम् उर्वरासामित्युर्वरासाम् घनम् दस्युभ्यः दस्युभ्यो अभिभूतिम् दस्युभ्य इति दस्युभ्यः अभिभूतिमुग्रम् अभिभूतिमित्यभिभूतिम् उग्रमित्युग्रम् उत वाजिनम् वाजिनम् पुरुनिषिद्ध्वा आनम् दधिक्राम् पुरुनिषिद्ध्वा आनमिति पुरुणिः सिद्ध्वा आनम् दधिक्रामो ददतुः दधिक्रामिति दधिक्राम् ओङ्गित्यों ददथुर्विश्वकृष्टिम् विश्वकृष्टिमिति विश्वकृष्टिम् ऋप्यम् श्येनम् श्येनम् प्रोषितप्सुम् पृषितप्सु बाशुम् पृषितप्सुमिति पृषितप्सुम् आशुम् चर्कृत्यम् चर्कृत्यमर्यः अर्यो नृपतिम् नृपतिम् न नृपतिमिति नृपतिम् न शूरम् शूरमिति शूरम् यं सीमनो अनुप्रपते एव प्रपते एव द्रवन्तम् प्रपते वेति प्रपता इव द्रवन्तम् विश्वाः विश्वः पूरुः पूरुर्मदहति मदाति हर्षामानः हर्षामान इति हर्षामानः पड्भिर्गृध्यन्तम् पड्भिरिति पटभिः गृध्यन्तम् मेधयुम् मेधयुन्न मेधजमिति मेधयुम् न शूरम् शूरम् रथतुरम् रथतुरम् वातहमिव रथतुरमिति रथतुरम् वातामिव ध्रजन्तम् वातामिवेति वातम् इव ध्रजन्तमिति ध्रजन्तम् यस्मा स्वारुन्धानः आरुन्धानो गध्या आरुन्धानजित्या आरुन्धानः गध्या समत्सु समत्सु सनूतरः समत्स्विति समत्सु सनोतरश्चरहति सनोतर इति सनोतरः चराति गोषु गोषु गच्छन् गच्छन्निति गच्छन् आविर्जीको विदथा आविर्जीकजित्याभिः रहजीकः विदथा निचिक्यत् निचिक्यत्तिरः निचिक्यदिति निचिक्यहत् तिरो आरतिम् अरतिम् परि पर्यापाः आपा आयोः आयोरित्यायोः उत स्म स्वैनम् एनम् वस्त्रमथिम् वस्त्रमथिन्न वस्त्रमथिमिति वस्त्रमथिम् न तायुम् तायुमनो अनुक्रोशन्ति क्रोशन्ति क्षितजाः क्षितजो भरेषु भरेष्विति भरेषु नीचायमानम् अजामानम् जसूरिम् जसूरिन्न न श्येनम् श्येनम् श्रवाः श्रवश्च चाच्छा अच्छा आपशुमत् पशुमच्च पशुमदिति पशुमत् च यूथम् यूथमिति यूथम् उत स्म स्मासु आसु प्रथमः प्रथमः सरिष्यन् सरिष्यन्नि निवेवेति वेवेति श्रेणीभिः श्रेणीभिरथानाम् श्रेणीभिरिति श्रेणिभिः रथानामिति रथानाम् सृजम् कृण्वानः कृण्वानो जन्याः जन्यो न शुभ्वा शुभ्वा रेणुम् रेणुम् रेरीहत् रेरीहत् किरणम् किरणम् दरश्वान् दरश्वानिति दरश्वान्। उदस्यः स्य वाजी वाजी सहोरिः सहोरिर्ऋतावा ऋतावा शुश्रूषमाणः ऋतवे शुश्रूषमाणस्तन्वा तन्वा समर्ये समर्य इति समर्ये तुरयतेषु यतेषु तुरजन् तुरजन् ऋजिप्यः ऋजिप्योऽधि अधिभ्रुवोः भ्रुवोः कीरते किरते रेणुं रेणुमृञ्जन् रञ्जन्नित्यृञ्जन् उदस्मा स्वास्य अस्य तन्यतोरिव तन्यतोरिवद्योः तन्यतोरिवेति तन्यतोः इव द्योर्घायतः घायतो अभियुजाः अभियुजो भजन्ते अभियुजजित्याभियुजाः भजन्त इति भजन्ते यदा सहस्रं सहस्रमभि अभिषीं सीमयोऽधीत् अयोऽधीत् दुर्वर्तुः दुर्वर्तु स्म दुर्वर्तुरिति दुर्वर्तुः स्मा भवति भवति भीमः भीमरञ्जन् रञ्जन्नित्यृञ्जन् उतस्मा अस्य पणयन्ति जनाः जनाः ज्योतिं ज्योतिं कृष्टिप्रः कृष्टिप्रो अभिभूतिं कृष्टिप्रजते कृष्टिप्रः अभिभूतिमाशोः अभिभूतिमित्यभिभूतिम् आशोरित्याशोः उतैनम् एनमाहुः आहुः समिधे समिधे विजन्ताः समिधयते समिधे विजन्तः परा विजन्त इति विजन्ताः परा दधिक्राः दधिक्रा आसरत् दधिक्रा इति दधिक्राः असरत् सहस्रैः सहस्रैरिति सहस्रैः आदाधिक्राः दधिक्राः शवसा दधिक्रा इति दधिक्राः शवासा पञ्च पञ्च गृष्टीः गृष्टीः सूर्या इव ज्योतिषा सूर्यादिवेति सूर्याः इव ज्योतिषापः अपस्तहतारा तदानेति तदाना सहस्रदाः शतसाः सहस्रदा इति सहस्रसाः शतसा वाजी शतसा इति शतसाः वाच्यर्वा अर्वा प्रणक्तु प्रणक्तु मध्वा मध्वासं समिमा इमा वचांसि वचांसीति वचांसि आशुन्दाधिक्रां दधिक्रान्तं दधिक्रामिति दधिक्रां त्वमुनो ओङ्गित्यों नुष्टः वाम स्तवाम दिवः दिवस्पृथिव्याः पृथिव्या उत उत चर्किराम चर्किरामेति चर्किराम उच्छन्तीर्मां मामुषसाः उषसः सूदयन्तु सूदयन्त्वति अति विश्वानि विश्वानि दुरितानि दुरितानि पर्षन् दुरितानीति दुहितानि पर्षन्निति पर्षन् महश्चर्कर्मि चर्कर्म्यर्वातः अर्वातः क्रतुप्राः क्रतुप्रादाधिक्राव्णाः क्रतुप्रा इति क्रतुप्राः दधिक्राव्णः पुरुवारस्य दधिक्राव्ण इति दधिक्राव्णाः पुरुवारस्य वृष्णाः पुरुवारस्येति पुरुवारस्य वृष्ण इति वृष्णाः यं पूरुभ्यः पूरुभ्यो दीदिवांसम् पूरुभ्य इति पूरुभ्यः दीदिवांसन्न दीदिवांसमिति दीदिवांसम् नाग्निम् अग्निम् ददथोः ददथुर्मित्रावरुणा मित्रावरुणा ततोरिम् ततोरिमिति ततोरिम् यो अश्वस्य अश्वस्य दधिक्राप्नाः दधिक्राव्णो अकारीत् दधिक्राव्ण इति दधिक्राव्णाः अकारीत् समिद्धे समिद्धे अग्नौ समिद्ध इति संइद्धे अग्ना उषसाः उषसो व्यष्टौ व्यष्टाविति वि उष्टौ अनागसन्तम् तमदीतिः अदितिः कृणोतु कृणोतु सः स मित्रेण मित्रेण वरुणेन वरुणेन सजोषाः सजोषा इति सजोषाः दधिक्राव्णा इषः दधिक्राव्नजति दधिक्राव्णाः इष ऊर्जः ऊर्जो महः महो यद् यदमन्महि अमन्महि मरुतां मरुतां नाम नाम भद्रम् भद्रमिति भद्रम् स्वस्तये वरुणम् वरुणम् मित्रम् मित्रमग्निम् अग्निम् हवामहे हवामह इन्द्रम् इन्द्रम् वज्रबाहुम् वज्रबाहुमिति वज्रबाहुम् इन्द्रमिवेत् इन्द्रमिवेतीन्द्रम् इव इदुभये उभये वि विह्वाजन्ते वयन्त उदीरानाः उदीराना यज्ञम् उदीराना यत्युत ईरानाः यज्ञमुपप्रयन्ताः। उपप्रजन्तजत्योपप्रजन्ताः। दधिक्रामसूदानम् दधिक्रामिति दधिक्राम् ॐ यत्यों सूदानम् मर्त्याय ददथोः ददथुर्मित्रावरुणा मित्रावरुणानः नो अश्वम् अश्वमित्यश्वम् दधिक्राव्णो अकारिषम् दधिक्राव्ण इति दधिक्राव्णाः अकारिषम् जिष्णोः जिष्णोरश्वस्य अश्वस्य वाजिनाः वाजिन इति वाजिनाः सुरभिनाः नो मुखा मुखा आकरत् करत् प्रणाः न आयूंषि आयूंषि दारिषत् दारिषदिति दारिषत् दधिक्राव्ण इति दधिक्राव्णाः इदुनो ॐ यत्यों चर्किराम चर्किराम विश्वाः विश्वा इत् यन्माम् मामुषसाः उषसः सोदयन्तु सोदयन्त्विति सोदयन्तु अपामग्नेः अग्नेरुषसाः उषसः सूर्यस्य सूर्यस्य बृहस्पतेः बृहस्पतेराङ्गिरसस्य आङ्गिरसस्य जिष्णोः जिष्णोरिति जिष्णोः सत्त्वा भरिषः भरिषो गविषः गविषो दोवन्यसत् गविषयते गो इषः दुवन्यसच्छ्रावस्यात् दुवन्यसदिति दुवन्यसत् शवस्यादिशः इष उषसाः उषसस्तुरन्यसत् तुरन्यसदिति तुरन्यसत् सत्यो द्रवः द्रवो द्रावरः द्रवरः पादङ्गरः पदङ्गरो दधिक्रावा दधिक्रावेशम् दधिक्रावेति दधिक्रावा इषमोर्जम् ऊर्जम् स्वाहा स्वर्जनत् जनतति जनत् उतस्मा स्मास्य अस्य द्रवातः द्रवातस्तुरञ्जतः तुरञ्जतः पर्णम् पर्णम् न वेः वेरनो अनुहुवाति वाति प्रगद्भिनाः प्रगद्भिनयति प्रगद्भिनाः श्येनस्य एव ध्वजातः श्येनस्येवेति श्येनस्य इव ध्वजातो अङ्कसम् अङ्कसम् परि परेदधिक्राम्णाः दधिक्राम्णः स्वः दधिक्राम्णयति दधिक्राम्णाः सहोर्जा ऊर्जा तरित्रतः तरित्रत इति तरित्रतः उतस्यः स्य वाजी वाजी क्षिपणिम् क्षिपणिम् तुरण्यते तुरण्यति ग्रीवायाम् ग्रीवायाम् बद्धः बद्धो आपिकक्षे अपिकक्ष आसने अपिकक्षयत्यापिकक्षे आसनेत्यासने कृतम् दधिक्राः दधिक्रा अनो दधिक्रा इति दधिक्राः अनो सन्तवे त्वत् सन्तवे त्वत्पथाम् सन्तवे त्वदिति सन्तवे त्वत् पथामङ्गांसि अङ्गांस्यनो अन्वापणी भणत् आपणे भणदित्यापणे भणत् हंसः शुचिषत् शुचिषद्वसोः शुचिसदिति शुचिसत् वसोरन्तरिक्षसत् अन्तरिक्षसद्धोता अन्तरिक्षसदित्यन्तरिक्षसत् होता वेदिषत् वेदिषदतिथिः वेदिसदिति वेदिसत् अदेधर्दुरोणसत् दुरोणसदिति दुरोणसत् नृषद्वारसत् नृषदिति नृसत् वरसद् दसत् वरसदिति वरसत् ऋतसद्यो मसत् ऋतसदित्योदसत् व्योमसदब्जाः व्योमसदिति व्योमसत् अब्जा गोजाः अब्जा इत्यब्जाः गोजा ऋतजाः गोजा इति गोजाः ऋतजा अद्रिजाः ऋतजा इत्यृतजाः अद्रिजा ऋतम् अद्रिजा इत्यद्रिजाः ऋतमित्रतम् इन्द्राकः को वा वाम् वरुणा वरुणा सुम्नम् सुम्नमाहप आपस्तोमाः स्तोमो हविष्मान् हविष्मान् अमृताः अमृतो न होता होतेति होता यो वाम् वाम् हृदि हृदि क्रतुमान् क्रतुमान् अस्मत् क्रतुमानति क्रतुमान् अस्मदुक्तः उक्तः पस्पर्शात् पस्पर्शादिन्द्रावरुणा इन्द्रावरुणा नमस्वान् नमस्वानिति नमस्वान् इन्द्राः हयः यो वरुणा वरुणा चक्रे चक्र आपी आपी देवौ आपी इत्यापी देवो मर्ताः मर्तः सख्याय सख्याय प्रयस्वान् प्रयस्वानिति प्रयस्वान् सहन्ति हन्ति वृत्रा। वृत्रा समिथेषु समिथेषु शत्रून् समिथेष्विति समिथेषु शत्रूनवोभिः अवोभिर्वा अवोभिरित्यवाहभिः वा महद्भिः महद्भिः सह महद्भिर्ते महद्भिः स प्रशृण्वे शृण्व इति शृण्वे इन्द्राः रत्नम् रत्नम् वरुणा वरुणाधेष्ठा धेष्ठेत्था इत्था नृभ्यः नृभ्यः शतमानेभ्यः नृभ्य इति नृभ्यः शशमानेभ्यस्ता ते जिता यदि सखाय सखाय सख्याय सख्याय सोमैः सोमैः सुतेभिः सुतेभिः सुप्रयसा सुप्रयसा मादयैते सुप्रयसेते सुप्रयसा मादयैते इति मादयैते इन्द्र युवम् युवम् वरुणा वरुणादिद्युम् दिद्युमस्मिन् अस्मिन्नोरिष्ठम् ओरिष्ठमुग्रा उग्राणि निवाधिष्टम् वधिष्ठम् वज्रम् वज्रमिति वज्रम् यो नाः नो दुरेवाः दुरेवो वृकतीः दुरेव यते दुहो एवाः वृकतिर्दभेदेः दभेदस्तस्मिन् तस्मिन् विमाथामभिभूति अभिभूत्योजाः अभिभूतीत्यभिभूति ओजत्योजाः इन्द्र युवम् वारुणा भूतमस्याः अस्याधियः धियः प्रेतारा प्रेतारा वृषभेव वृषभेव धेनोः वृषभेवेति वृषभा इव धेनोरिति धेनोः सा नाः नो दुहीयत् दुहीयद्यवासेव यवासेव गत्वी यवासेवेति यवासा इव गत्वी सहस्राधारा सहस्राधारा पयसा सहस्राधारेति सहस्रधारा पयसा मही मही गौः गौरिति गौः तोके हिते हिते तनये तनाय उर्वरा आसु शूराः सूरो दृशीके दृशीके वृषाणः वृषाणश्च च पोंस्ये पोंस्ये इति पोंस्ये इन्द्राणः नो अत्र अत्र वरुणा वरुणा स्याताम् स्यातामवोभिः अवोभिर्दस्मा अवोभिरित्यवाहभिः दस्मा परिहितज्ञायाम् परिहितज्ञायामिति परिहितज्ञायाम् युवामित् यद्धि ह्यवहसे अवहसे पूर्व्याय पूर्व्याय परि परिप्रभूति प्रभूति गविषाः प्रभूति इति प्रभूति गविषस्वापि गविष इति गो इषाः स्वापि इति सु आपि प्रणीमहे सख्याय सख्याय प्रियाय प्रियाय शूरा शूरा मंहिष्ठा पितरे एव शम्भो पितरेवेति पितरा इव शम्भो इति शम्भो तावाम् वाम् धियाः धियो वहसे अवहसे वाजयन्तीः वाजयन्तीराजिम् वाजयन्तीरिति वाजयन्तीः आजिन्न न जग्मुः जग्मुर्युवयोः युवयोः सुदानो युवयोरिति युवयोः सुदानो इति सुदानो श्रियेण न गावाः गाव उपसोमम् सोमहमस्थुः अस्थुरिन्द्रम् इन्द्रम् गिराः गिरो वरुणम् वरुणम् मे मनीषाः मनीषा इति मनीषाः इमा इन्द्रम् इन्द्रम् वरुणम् वरुणम् मे मनीषाः मनीषा अग्मन् अग्मन्नुप उपद्रवीणम् द्रवीणमिच्छमानाः इच्छमाना इति इच्छमानाः उभे इमस्थुः अस्थुर्जोष्टारा इव जोष्टारा इव वस्वाः जोष्टारा इवेति जोष्टाराः इव वस्वो रग्भीरिव रग्भीरिव श्रवसः रग्भीरिवेति रग्भीः इव श्रवसो भिक्षमाणाः भिक्षमाणा इति भिक्षमाणाः अश्व्यस्यत्मना त्मना रथ्यस्य रथ्यस्य पुष्टेः पुष्टेर्नित्यस्य नित्यस्य राजः राजः पताजः पताजस्याम श्यामेति श्याम राजक्राणौ चक्राणा ऊतिभिः ऊतिभिर्नव्यासेभिः ऊतिभिरित्योतिभिः नव्यासेभिरस्मत्रा अस्मत्रा राजाः अस्मत्रेत्यस्मत्रा राजो निजुताः निजुतः सदन्ताम् निजुत इति नियुताः सदन्तामिति सदन्ताम्। आनाः नो बृहन्ता बृहन्ता बृहदेभिः बृहदेभिरोति ऊती इन्द्र यातं वरुण वाचा सातु सातु यद्यवः प्रदानासु प्रक्रीळान् तस्य प्रक्रीळानिति प्रक्रीळाः तस्य वां स्याम सनितारा आजेः आदेरित्याजेः मम द्विता राष्ट्रं क्षत्रियस्य विश्वायोः विश्वायोर्विश्वे विश्वायोरुदे विश्व आयोः विश्वे अमृता यथा आनः न यतिः क्रतुं सजन्ते वरुणस्य देवाः राजा अहमि कृष्टेरुपमस्य वव्रेः उपमस्येत्युपमस्य वव्रेरिति वव्रेः अहं राजा वरुणो मह्यं तान्यासुर्या अहनि असुर्या आनि प्रथमा आरजन्त धारयन्ते ते धारयन्त क्रतुं सजन्ते वरुणस्य देवा राजा आमि कृष्टेरूपमस्य वव्रेः अहमिन्द्राः इन्द्रो वरुणस्ते ते माहित्वा ते इति ते महित्वोर्वी महित्वे ते महित्वा उर्वे गभीरे उर्वे इत्युर्वे गभीरे रजासि गभीरे इति गभीरे रजासि सुमेके रजासि इति रजसि सुमेके इति सुमेके त्वष्टे एव विश्वा त्वष्टे वेदि त्वष्टा इव विश्वा भुवनानि विद्वान् समैरयम् ऐरजं रोदासि धारयम् रोदासि इति रोदसी धारयम् च चेति च अहमपः अपो अपिन्वम् अपिन्वमुक्षमानाः धारयम् धारयन् दिवम् सदहन रतस्येत्रतस्य ऋतेन पुत्रो अदितेः ऋता भूत ऋतवेत्युत वा उत त्रिधातु प्रथजत् त्रिधात्विति प्रथजद्वि विभूम भूमेति भूम मान्नराः नरः स्वश्वाः वाजयन्तः स्वश्वा इति सो अश्वाः वाजयन्तो मां वृताः समरहणे हवन्ते समरानयते सम् अरहणे हवन्त इति हवन्ते कृणाम्याजिम् आजिम् मघवाहम् मघवेति मघवा अहमिन्द्राः इन्द्र इयर्मि रेणुमभिभूत्योजाः अभिभूत्योजाजित्यभिभूति ओजाः अहन्ता ता विश्वाः चकरम् नकेः नकिर्मा मा दैव्यम् सहो वरते अप्रातीतमित्यप्रातीतम् यन्मा मा सोमा आसो ममदन् यदुक्था उक्थोभे उभे भायेते उभे यत्युभे भयेते रजासि भयेते इति भयेते रजासि अपारे रजासि इति रजसि अपारे इत्यपारे विदुष्टे ते विश्वा भुवनानि तस्य ता प्रब्रवीषि वरुणाय वेध इति वेधः त्वं वृत्राणि शृण्विषे जघन्वान् त्वं वृतान् हरिणा इन्द्र सिन्धून् सिन्धून् अस्माकमत्र पितरस्थ आसन् सप्त ऋषयो दौर्गहे बध्यमाने दौर्गह इति दौर्गहे बध्यमानयते बध्यमाने त आयजन्त अयजन्त त्रसरस्युमस्याः अस्या इन्द्रम् न वृत्रतुरः मध्वदेवम्। वृत्रतुरमिति वृत्रतुरम् अर्धदेवमित्यर्ध देवम् पुरुकुत्सानीः पुरुकुत्सानीति पुरुकुत्सानि हिवा वामदा आशत् तदा आशद्धव्येभिः हव्येभिरिन्द्रावरुणा इन्द्रावरुणा नमोभिः नमोभिरिति नमःभिः अथा राजानम् राजानम् त्रसरस्युम् त्रसरस्युमस्याः अस्या वृत्रहनम् वृत्रहनम् ददथुः वृत्रहनमिति वृत्रहनम् ददथुरर्धदेवम् अर्धदेवमित्यर्धदेवम् राजा वयम् वयम् सातपांसाः ससवांसो मदेम ससवांसयते ससवांसाः मदेम हव्येन हव्येन देवाः देवा यवासेन यवासेन गावाः गाव इति गावाः तान् धेनुम् धेनुमिन्द्रावरुणा इन्द्रावरुणा युवम् युवन्नाः नो विश्वाः विश्वाः आधत्तम् धत्तमनापस्फुरन्तीम् अनापस्फुरन्तीमित्यनापस्फुरन्तीम् कपुश्रवत् ॐ यज्ञों शवत्कतमः कतमो यज्ञियानाम् यज्ञियानाम् वन्दारु वन्दारु देवः देवः कतमः कतमो जुषाते जुषात इति जुषाते कस्येमाम् इमाम् देवीम् देवीममृतेषु अमृतेषु प्रेष्ठाम् प्रेष्ठाम् हृदि हृदि श्रेषाम श्रेषाम सुष्टुतिम् सुष्टुतिम् सोहव्याम् सुस्तुतिमिति सुस्तुतिम् सुहव्यामिति सुहव्याम् को मृळाति मृळाति कतमः कतम आगहमिष्ठः आगामिष्ठो देवानाम् आगामिष्ठ यत्यागहमिष्ठः देवानामुकतमः ॐ यत्यो कतमः शम्भाविष्ठः शम्भाविष्ठ इति शम्भाविष्ठः रथाङ्कम् कमा आहुः आहुर्द्रवदश्वम् द्रवदश्वमाशुम् द्रवदश्वमिति द्रवत् अश्वम् आशुं यम् सूर्यस्य सूर्यस्य दुहिता दुहिता वृह्णीत अवृह्णीतेति वृह्णीत मक्षूहि हिष्म स्मा गच्छथः गच्छथ ईवातः ईवातो द्योन् द्योनिन्द्राः इन्द्रो न शक्तिम् शक्तिम् परितज्ञायाम् परितज्ञायामिति परितज्ञायाम् दिव आजाता आजाता दिव्या आजातेत्या जाता दिव्या सुपर्णा सुपर्णा कया सुपर्णेति सुपर्णा कया शचीनाम् शचीनाम् भवतः भवतश्चतिष्ठा सतिष्ठेति सतिष्ठा का वा वाम्भूत् भूतुपहमादिः उपहमादिः कया उपहमादिरित्युपमादिः कया आनः न आश्विना आश्विना अश्विना गमतः गमथो हूयमाना हूयमानेति हूयमाना को वा वां महः महश्चेत् चेत्यदासः यदासो अभीके अभीका पुरुष्यतम् पुरुष्यतम् माध्वी माध्वीरस्रा माध्वीरि माध्वी रस्रानः न ऊती ऊतीत्यूती कुरुवां वां रथाः रथः परि परिनक्षति नक्षति द्यां द्यामायत् आयत् यत्समुद्रात् समुद्रादभि अभिवर्तते वर्तते वां वामिति वां मध्वा माध्वी माध्वी मधो माध्वी माध्वी मधो वां वां वृषायन् वृषायन् यत् यत्सें सें वा वां वृक्षाः वृक्षो भुरजन्त भुरजन्त पक्वाः पक्वा इति पक्वाः सिन्धुर्ह हवा वां रसया रसया सिञ्चत् सिञ्चदश्वान् अश्वान् घृणा घृणावयाः वयोरुषासाः अरुषासः परि परिग्मन् मन्यतिग्मन् तदोषो ॐ यत्यो सुवां वामचिरम् अचिरम् चेति चेति यानम् यानं येन येन पति पति भवासः पति इति पति भवासः सूर्यायाः सूर्याया इति सूर्यायाः इहेह यत् इहेहेतीह इह यद्वा वां समना समनापवृक्षे अवृक्षे सा सेयम् इयमस्मे अस्मे सुमतिः। अस्मे इत्यस्मे सुमतिर्वाजरत्ना सुमतिरिति सुमतिः वादरत्नेति वादरत्ना गुरुष्यतम् जरितारम् जरितारं युवम् युवम् हश्रितः श्रितः कामाः कामो नासत्या नासत्या युवद्रिके युवद्रिकिते युवद्रिके तं वां रथं भजमद्याहुवेम पृथुद्रजमश्विना पृथुद्रजमते पृथुद्रजम् अश्विना सङ्गातिम् सङ्गातिम् गोः सङ्गातिमिति सङ्गातिम् गोरिति गोः यः सूर्याम् सूर्याम् वहति वहति बन्धुरायुः बन्धुरायुर्गिर्वाहसम् बन्धुरयुरिति बन्धुरायुः गिर्वाहसम् पुरुतमम् पुरुतमम् वसूयुम् पुरुतममिति पुरुतमम् वसुयुमिति वसुयुम् युवम् श्रियम् श्रियः अश्विना अश्विना देवता देवता ताम् ताम् दिवाः दिवो नपाता नपाता वनसः वनसः शचेभिः शचेभिरिति शचेभिः युवोर्वपोः वपोरभि अभिवृक्षाः वृक्षः सृजन्ते सृजन्ते वहन्ति वहन्ति यत् यत्काकुहासाः ककुहासो रथे रथे वाम् वामिति वाम् को वाम् वामद्य अद्याकारते करते रातहव्यः रातहव्य ऊतये रातहव्य इति रातहव्यः ऊतये वा सुतपेयाय सुतपेयाय वा सुतपेयायेति सुतपेयाय वार्कैः अर्कैरित्यर्कैः ऋतस्य वा वनुषे वनुषे पूर्व्याय पूर्व्याय नमः नमो येमानः येमानो अश्विना अश्विनावह वर्तते आवह वर्तते ववर्तरिति ववर्तते हिरण्ययेन पुरुभो पुरुभो रथेन पुरुभो इति पुरुभो रथेनेमम् इमं यज्ञम् यज्ञम् नासत्य नासत्योप उपह जातम् जातमिति जातम् विवाथगिते इन्मधूनः मधूनः सोम्यस्य सोम्यस्य दधाथः दधातो रत्नम् रत्नम् विधते विधते जनाः जनायेति जनाः आनाः नो जातम् जातम् दिवः दिवो अच्छा अच्छा पृथिव्याः पृथिव्या हिरण्ययेन हिरण्ययेन सुवृता सुवृता रथेन सुवृतेते सुवृता रथेनेति रथेन मा वामन्ये अन्येनि नियमन् हिमम् देवयन्ताः देवयन्तः सम् देवयन्तजते देवयन्ताः संयत् यद्ददे ददे नाभिः नाभिः पूर्व्या पूर्व्या वाम् वामितिः वाम् नूनाः नो रजिम् रजिम् पूर्वीरम् पूर्वीरम् बृहन्तम् पूर्वीरमिति पूर्वीरम् बृहन्तम् दस्रा दस्रा मिमाथामुभयेषु उभयेष्वस्मे अस्मे इत्यस्मे नरो यत् यद्वा वामश्विना अश्विना स्तोमम् स्तोममावन् आवन् सधस्तोतिम् सधस्तोतिमादमेधासाः सधस्तोतिमिति सधस्तोतिम् आदमेधासो अग्मन् आदमेधासगित्या आदमेधासाः अग्मन्नित्यग्मन् इहेह यद्वां समनापा वृक्षे सेयमस्मे सुमतिर्वा आजरत्ना पुरुषतं जरितारं युवं हश्रितः कामो नासत्यायुभद्रिक एषस्यः स्य भानुः भानुरुत् उदीयर्ति यर्ति युज्यते युज्यते रथाः रथः परिज्मा परिज्मा दिवः परिज्मेति परिज्मा दिवो अस्य अस्य सानहवि सानवीति सानहवि वृक्षासो अस्मिन् अस्मिन् मिथुनाः मिथुना अधि अधित्रजाः त्रजो धृतिः धृतिस्तुरीजाः तुरीजो मधूनः मधूनो वि विरप्सते रप्सत इति रप्सते उद्वा वां वृक्षासाः वृक्षासो मधुमन्तः मधुमन्त ईरते मधुमन्त इति मधुमन्तः ईरते रथाः रथा अश्वासः अश्वास उषसाः उषसो व्यष्टिषु व्यष्टिष्विदिवे उष्टिषु अपोर्णवन्तस्तमाः अपोर्णवन्तजत्याप ऊर्णवन्ताः तम आपरेवृतम् आपरेवृतम् परेवृतम् स्वाहा परेवृतमिति परेवृतम् स्वा अर्ण न शुक्रम् शुक्रम् तन्वन्ताः तन्वन्त आरजाः। आरजाः रज इति रजाः मध्वः पिबतं पिबतं मधुपेभिः मधुपेभिरासभिः मधुपेभिरिति मधुपेभिः आसभिरुत आसभिरित्यासभिः उत प्रियं प्रियं मधूने मधूने युञ्जाथां रथं रथमिति रथम् आवर्तनिं वर्तनिं मधूना मधूना जिन्वतः स्पतः पथो धृतिं धृतिं वहेथे वहेथे मधुमन्तं वहेथे इति वहेथे मधुमन्तमश्विना मधुमन्तमिति मधुमन्तम् अश्विनेत्यश्विना हंसासो ये वां मधुमन्तः मधुमन्तो अस्त्रिधाः मधुमन्त इति मधुमन्तः अस्त्रिधो हिरण्यपर्णाः हिरण्यपर्णा उहुवाः हिरण्यपर्णा इति हिरण्यपर्णाः उहुवा उषर्बुधाः उषर्बुध इत्योषः बुधाः उदप्रुतो मन्दिराः उदप्रुत इत्योदप्रुताः मन्दिनो मन्दिरिस्पृशाः मन्दिरिस्पृशो मध्वाः मन्दिरिस्पृश इति मन्दे निस्पृशाः मध्वो न मक्षाः मक्षः सवहनानि सवहनानि गच्छतः गच्छत इति गच्छतः स्वध्वरासो मधुमन्तः स्वध्वरास इति सु अध्वरासाः मधुमन्तो अग्नजाः मधुमन्त इति मधुमन्तः अग्नजा उस्रा उस्रा जहरन्ते जरन्ते प्रति प्रतिवस्तोः वस्तोरश्विना अश्विनेत्यश्विना यन्निक्तहस्तः निक्तहस्तस्तरणीः निक्तहस्त इति निक्तहस्तः तरणिर्विचक्षणः विचक्षणः सोमम् विचक्षण इति विचक्षणः सोमम् सुषाव सुषाव मधुमन्तम् सुषावेति सुषाव मधुमन्तमद्रेभिः मधुमन्तमिति मधुमन्तम् अद्रेभिरित्यद्रेभिः आके निपासो अहाभिः आके निपासजित्या आके निपासाः अहाभिर्दविध्वतः अहाभिरित्यहभिः दविध्वतः स्वाहा स्वाहा अन्नशुक्रम् तन्वन्त आरजाः सूरश्चित् चिदश्वान् अश्वान् युजानः ईजान ईयते ईयते विश्वान् विश्वान् अनुस्वधया स्वधया चेतथः चेतथस्पथः पथ इति पथः प्रवा वामवोचम् अवोचमश्विना अश्विना धियन्धाः धियन्धा रथाः धियन्धा इति धियन्धाः रथः स्वश्वाः स्वश्वो अजराः स्वश्वजति सु अश्वाः अजरो यः यो अस्ति अस्तीत्यस्ति येन सद्यः सद्यः परि परिरजांसि रजांसि याथः याथो हविष्मन्तम् हविष्मन्तम् तरणिम् तरणिम् भोजम् भोजमच्छ अच्छेत्यच्छ अग्रम् पिब पिबा मधूनाम् मधूनाम् सुतम् सुतम् वायो वायो दिविष्टिषु वायो इति हि वायो दिविष्टिष्विति त्वम् हि पूर्वपाः पूर्वपा असि पूर्वपा इति पूर्वपाः असीत्यसि शतेनानः नो अभिष्टेभिः अभिष्टेभिर्नियुत्वा अहन् अभिष्टेभिरित्यभिष्टेभिः नियुत्वाम् इन्द्रः सारथिः इन्द्रः सारथिरितीन्द्रः वायो सुतस्य वायो इति वायो सुतस्य त्रुम्पतम् त्रुम्पतमिति त्रुम्पतम् आवा वाम् सहस्रम् सहस्रम् हराजः हराज इन्द्रः वायो इन्द्रवायो अभि इन्द्रवायो इतीन्द्रः वायो अभिप्रजाः प्रज इति प्रजाः वहन्तु सोमः पीतले सोमा पीतले इति सोम पीतले रथम् हिरण्यबन्धुरम् हिरण्यबन्धुरमिन्द्रः वायो हिरण्यबन्धुरमिति हिरण्यबन्धुरम् इन्द्रवायो स्वध्वरम् इन्द्रवायो इतीन्द्रः वायो स्वध्वरमिति सु अध्वरम् आहि हि स्थाथाः स्थाथो दिविस्पृशम् दिविस्पृशमिति दिविस्पृशम् रथेन पृथुपाजहसा पृथुपाजहसा दाश्वांसम् पृथुपाजसेति पृथुपाजहसा दाश्वांसमुप उपः गच्छतम् गच्छतमिति गच्छतम् इन्द्रवायो इह इन्द्रवायो इतीन्द्रः वायो इहागहतम् आगहतम् गतमिति गतम् इन्द्रवायो अयम् इन्द्रवायो इतीन्द्रः वायो अयम् सुतः सुतस्तम् तम् देवेभिः देवेभिः सदोषहसा सदोषसेति स दोषहसा पिबातम् दाशुषाः दाशुषो गृहे गृह इति गृहे। इह प्रयाणम् प्रयाणमस्तु प्रजानमिति प्रयाणम् अस्तु वामिन्द्रः वायो विमोचनम् इन्द्रवायो इतीन्द्रः वायो विमोचनमिति विमोचनम् इह वां सोमः पीतले सोमपीतले इति सोमपीतले वायो शुक्रः वायो इति वायो शुक्रो अहयामि अयामि ते मध्वाः मध्वो अग्रम् अग्रम् दिविष्टिषु दिविष्टिष्विति दिविष्टिषु आयाहि याहि सोमः पीतले सोमापीतये स्पार्हः सोमापीतले इति सोमपीतले स्पार्हो देव देवनियुत्वात नियुत्वते ते नियुत्वात इन्द्रश्च वायो वायवेषा वायो इति वायो येषाम् सोमानाम् पीतिम् पीतिमर्हतः अर्हत इत्यर्हतः युवाम् हि यन्ति यन्ति इन्दावः इन्दावो निम्नम् निम्नमापाः आपो न सध्याक् सध्या अगिति सध्याक् वायविन्द्राः वायो इति वायो इन्द्रश्च शुष्मिना शुष्मिना सरथम् सरथम् शपथः सरथमिति सरथम् शपथस्पति पति इति पति युत्वन्तानः न ऊतजे ऊतज आयाहतम् आयातम् यातम् सोमः पीतले सोमपीतले इति सोमपीतले वां सन्ति सन्ति पुरस्पृहाः पुरस्पृहो नियुताः पुरस्पृहयते पुरस्पृहाः नियुतो दाशुषे नियुतयते नियुताः दाशुषे नरा नरेति नरा अस्मेताः अस्मेजित्यस्मे ता यज्ञवाहत यज्ञवाहतेन्द्रः वायो यज्ञवाहतेति यज्ञवाहत इन्द्रावायोनि इन्द्रावायो इतीन्द्रः वायो नियच्छतम् यच्छतमिति यच्छतम् विहि होत्राः होत्रा अवीताः अवीता विपाः विपो न राजाः राजो अर्यः अर्ययत्यर्यः वायवा चन्द्रेण वायो इति वायो आचन्द्रेण चन्द्रेण रथेन रथेन याहि याहि सुतस्य सुतस्य पीतले पीतले इति पीतले निर्युवानो अशस्तिः निर्युवान इति नियुवानः अशस्तेर्नियुत्वान् नियुत्वाङ् इन्द्रसारथिरितीन्द्रसारथिः वायवा चन्द्रेण रथेन याहि सुतस्य पीतये अनो कृष्णे कृष्णे वसोधिति कृष्णे इति कृष्णे वसोधिति ये माते वसोधिति इति वसोधिति ये माते विश्वपेशसा ये माते इति ये माते विश्वपेशतेति विश्वपेशसा वायवा चन्द्रेण रथेन याहि सुतस्य पीतले वहन्तु त्वा त्वा मनोयुजाः मनोयुजो युक्तासाः मनोयुजयति मनः युजाः युक्तासो नवतिः नवतिर्नव नवेति नव वायवा चन्द्रेण रथेन याहि सुतस्य पीतले वायो शतम् वायो इति वायो शतम् हरिहिनाम् युवस्व युवस्व पोष्यानाम् पोष्यानामिति पोष्यानाम् उत वा ते सहस्रिणाः सहस्रिणो रथाः रथ आयातु आयातु यातु पाजहसा पाजसेति पाजहसा इदं वामास्ये आस्ये हविः हविः प्रियम् प्रियमिन्द्रा बृहस्पति इति इन्द्रा बृहस्पति उक्थं मदाः मदश्च शस्यते शस्यत इति शस्यते अयं वां परिषिच्यते सिच्यते सोमाः सोमा इन्द्रा बृहस्पति इति इन्द्रा बृहस्पति चारुर्मदाय मदाय पीतले पीतले इति पीतले आनाः न इन्द्रा बृहस्पति गृहम् इन्द्रा बृहस्पति इति इन्द्रा बृहस्पति गृहमिन्द्राः इन्द्रश्च गच्छतम् गच्छतमिति गच्छतम् सोमपा सोमपीतये सोमपेते सोमपा सोमपीतये इति सोमपीतये अस्मे इन्द्रा बृहस्पति अस्मे इत्यस्मे इन्द्रा बृहस्पतिरयम्। इन्द्रा बृहस्पते रजम् धत्तम् शतग्विनमिते शतग्विनम् अश्वावन्तम् सहस्रिणम् अश्वहवन्तमित्यश्ववन्तम् सहस्रिणमिते सहस्रिणम् इन्द्रा बृहस्पते वयम् इन्द्रा बृहस्पते वयम् सुते गीर्भिर्हवामहे गीर्भिरते गेभिः हवामह इति हवामहे। अस्य सोमस्य पीतये सोमामिन्द्रा बृहस्पते पिबातम् इन्द्रा बृहस्पते इति इन्द्रा बृहस्पते पिबातम् दाशुषो गृहे गृहजति गृहे मादयेथाम् तदोकसेति तत ओकसा यस्तस्तम्भ सहसा विज्मः ज्मो अन्तान् बृहस्पतेः बृहस्पतिस्त्रिषधस्थः त्रिषधस्थो रवेण त्रिषधस्थ इति त्रिषधस्थः रवेणेति रवेण तम् प्रत्नास ऋषयो दीध्यानाः पुरो विप्राः दधिरे मन्द्रजिह्वमिति मन्द्राजिह्वम् धुनेतायः सुप्रकेतम् धुनेताय इति धुना ईतयः सुप्रकेतम् मदन्तः सुप्रकेतमिति सुप्रकेतम् मदन्तो बृहस्पते अभि ये नाः नस्ततस्रे तरस्रजति ततस्रे पृषन्तम् सृप्रमदब्धम् अदब्धमूर्वम् बृहस्पते रक्षातादस्य अस्य योनिमिति योनिम् बृहस्पते या परमा परावतताः परावदति परावत् अत आते तरतस्पृशाः ततस्पृशोणि ततस्पृश इत्यतस्पृशाः निषेदुः सेदुरिति सेदुः तुभ्यम् खाता अवता अद्रिदुग्धाः अद्रिदुग्धा इत्यद्रिदुग्धाः मध्वश्चोदन्त्यभिताः अभितो विरप्शमिति विरप्शम् बृहस्पतिः प्रथमम् जायमानो महो ज्योतिषः परमे व्योमन्निति व्योमन् सप्तास्यस्तु विजातः सप्तास्येति सप्त आस्यः तुविजातो रवेण तुविजात इति तुविजातः रवेण वि सप्तरश्मिरधमत् सप्तरश्मिरिति सप्तरश्मिः अधमत्तमांसि तमांसीति तमांसि सरत्तुभासरुक्वादा गणेन बलम् रुरोज फलिगम् रवेण फलिगमिति फलिगम् रवेणेति रवेण बृहस्पतिरुस्रियाः व्यसूदाः हव्यसूदः कणिकृतत् हव्यसूदयते हव्यसूदाः कणिकृतद्वावशतीः वावाशतीरुत् उदा आजदित्या आजत् एवा पित्रे विश्वदेवाय वृष्णे विश्वदेवायेति विश्वदेवाय वृष्णे यज्ञैर्वेधेम विधेम नमसा हविर्भिरते हविभिः बृहस्पते सुप्रजा वीरवन्तः सुप्रजा इति सुप्रजाः वीरवन्तो वयम् वीरवन्त इति वीरवन्तः वयम् स्याम पतायो रयीणामिति रयीणाम् स यद्राजा राजा प्रतिजन्यानि विश्वा प्रतिजन्यानीति प्रतिजन्यानि विश्वा शुष्मेण तस्थावभि अभिवीर्येण वीर्येणेति वीर्येण बृहस्पतिः यः सुभृतम् बिभर्ति सुभृतमिति सुभृतम् बिभर्ति वल्गूयते वन्दते वल्गुयतेति वल्गुयते वन्दते पूर्वभाजमिति पूर्वभाजम् स यत् क्षेति सुधीत ओकासि सुधीत इति सुधीतः ओकासि स्वे तस्मै तस्मा इळाः पिन्वते। पिन्वते विश्वदानीम् विश्वदानीमिति विश्वदानीम् तस्मै विशाः विशः स्वयम् स्वयमेव एवानमन्ते नमन्ते यस्मिन् यस्मिन् ब्रह्मा ब्रह्मा राजानि राजानि पूर्वाः पूर्व एति एतीत्येति अप्रातीतो जगति अप्रातीत इत्यप्रातीतः जगति सं धनानि धनानि प्रतिजन्यानि प्रतिजन्यान्युत प्रतिजन्यानीति प्रतिजन्यानि उत या सजन्या सजन्येति सजन्या अवस्य वेजः यो वरीवः वरीवः कृणोति कृणोति ब्रह्मणे ब्रह्मणे राजा राजातं तमहवन्ति हवन्ति देवाः देवा इति देवाः इन्द्रश्च च सोमम् सोमम् पिबतम् पिबतम् बृहस्पते बृहस्पतेऽस्मिन् अस्मिन् यज्ञे यज्ञे मन्दसाना मन्दसाना वृषन्वसो वृषन्वसो इति वृषन्वसो आवां विशन्तु विशन्त्विन्दवः इन्दवः स्वाभुवाः स्वाभुवोऽस्मे स्वाभुवयते आभुवाः अस्मे रजिम् अस्मे इत्यस्मे रयिम् सर्ववीरम् सर्ववीरन्नि सर्ववीरमिति सर्ववीरम् यच्छतम् यच्छतमिति यच्छतम् बृहस्पत इन्द्र इन्द्रवर्धातम् वर्धातन्नः नः स चा सा वां सुमतिः सुमतिर्भूतु सुमतिरिति सुमतिः भूत्वस्मे अस्मे इत्यस्मे अविष्टम् धियाः धियो जिगृतम् जिगृतम् पुरन्धीः पुरन्धीर्जजस्तम् पुरन्धीरिति पुरन्धीः जजस्तमर्यः अर्यो मनुषाम् मनुषामरातीः अरातीरित्यरातीः। हरिः ओम्। इति तृतीयाष्टके सप्तमोऽध्यायः। ஸ்ரீ குருப்யோ நமஹ. ஸ்ரீ ஆச்சாரியர்களுடைய பரிபூர்ண அனுகிரகத்தோடு இந்த ஆஸ்திக தர்மம் என்றதான இந்த ஸ்தாபனமானது ஆஸ்திக மகாஜனங்கள் அனைவருக்கும் பலவிதமான சத்காரியங்களில் ஈடுபடும்படியாக பிரேரணை பண்ணி வருது. அந்த ரீதியில் முக்கியமாக நமக்கு சந்தியாவந்தனமானது ரொம்ப முக்கியமானது. ஸ்ரீ ஆச்சாரியருடைய உத்தரவின் பேரில் திராவிட சம்பிரதாயம் தமிழ், சமஸ்கிருதம், மலையாள மொழிகளிலும், ஆந்திர சம்பிரதாயம் தமிழ், சமஸ்கிருதம், தெலுங்கு லிபிகளிலும் இந்த புஸ்தகமானது வெளியிடப்பட்டுள்ளது. மேலும் இந்த கர்மாக்களை செய்வதற்கு பஞ்சாங்கம் மிகவும் முக்கியமானது. அந்த பஞ்சாங்கமானது வாக்கிய முறைகளிலும் திருக்கணித முறைகளிலும் கணிக்கப்பட்டு பாரம்பரியமாக வருகிறது. அது நாம் இருக்கும் இடத்தின் சூரிய உதயத்தை மையமாக கொண்டோ அல்லது சமீபத்திய இடத்தின் சூரிய உதயத்தை மையமாக கொண்டோ கணிக்கப்பட்டு இருந்தால்தான் சரியான ஒரு அது கணிதமானது பூர்ணமாக இருக்கும் என்பதனால் நமது ஆஸ்திக தர்மம் பப்ளிகேஷன் மூலமாக இந்தியாவின் முக்கிய நகரங்களான சென்னை, மும்பை, டெல்லி, கல்கத்தா, பெங்களூர், ஹைதராபாத் மற்றும் கோயம்புத்தூர், மதுரை, தஞ்சாவூர் போன்ற நகரங்களுக்கும் சேர்த்தும் 9 இடங்களுக்காக இந்த பஞ்சாங்கம் அளிக்கப்பட்டு கடைகளிலும் ஸ்தாபனங்களிலும் மட்டங்களிலும் மேலும் நேரடியாகவும் விற்பனை செய்து வருகிறோம். அனைவரும் அதனை பெற்று கர்மாக்களை சரிவர செய்யுமாறு கேட்டுக்கொள்கிறோம். அனைவரும் ஆஸ்திகதர்மம் .org என்னும் இணையதளத்தின் மூலமாக நாம் அதில் இருக்கக்கூடியதான விடயங்களை பெற்றுக்கொண்டு மேலும் சந்தேகங்களுக்கு 9940100056 என்ற நம்பருக்கு வாய்ஸ் மெசேஜ் செய்து வாட்ஸ்அப் மூலமாக வாய்ஸ் மெசேஜ் செய்து தங்களுடைய சந்தேகங்களை போக்கிக் கொண்டு இந்த இணையதளத்தின் மூலமாக வெளியிடப்பட்டுள்ள ஆவணிவட்ட சங்கல்பம், தர்ப்பண சங்கல்பங்கள், விரத பூஜா சங்கல்பங்களையும் பெற்று அனைவரும் கர்மாக்களை செய்வோம், பலனை அடைவோம், பிறவி பயனை அடைவோமாக. ஹரஹர சங்கர, ஜெய ஜெயசங்கரா.